श्रीमन्नारायणीयं 21வது दशकं मोक्षाब्धिरागम् मध्योद्भवे भुवैलावृतनाम्नि वर्षे गौरीप्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुदिभिः समुपास्यमानं सङ्घर्षणात्मकमधीश्वरसंश्रये त्वां भद्राश्वनामकैलावृतपूर्ववर्षे भद्रश्रवोभिऋषिभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तं ध्यायामि दक्षिणगदे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैर्परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेघशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तं वर्षे प्रदीचिललितात्मनिकेतुमाले लीलाविशेषललितस्मितशोभनागं लक्ष्म्या प्रजापतिसुदैश्च निषेव्यमाणं तस्या प्रियाय धृतकामतनुं भजे त्वां रम्येऽप्युदीचि खलु रम्यगनाम्नि वर्षे दद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममत्सरहृत्सुबान्धं मत्स्याकृतिं भुवननाथ भजे भवन्तं वर्षे हिरण्मयसमाग्वयमौतरागम् आसीनमद्रिधृतिकर्मटकामटाङ्गं संसेवते पितृगणप्रवरोर्यमायं तं त्वां भजामि भगवन् परिचिन्मयात्मन् किञ्जोद्धरेषु कुरुषो प्रिययादरण्या संसेवितो महितमन्त्रनुदिप्रभेदैः दंश्राग्रगृष्टगणभृष्टगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुदयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिरामपरमाद्भुतरूपशाली रामात्मकपरिलसन् परिभागि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिग साधुजनाभिरक्षी नारायणो नरसगः परिपाहि भूमन् प्लाशेर्करूपमहिषाल्मलइन्दुरूपं द्वीपे भजन्ति कुशनामनिवग्निरूपं क्रौञ्जेम्बुरूपमदवायुमयं च शाङ्गे त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडप्रकरैर्गृहैः च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्दिनरगं मम सिन्धुशायिन् पातालमूलभुविशेष तनुं भवन्तं लोलैककुण्टलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिर्जुष्टं भजे हरगदान् गुरुगेहनाथ श्रीहरे नमः।